हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहा ताम् आवहजातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् अस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवीजुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीम् पद्मे स्थितां पद्मवर्णां तां यो वह्वये श्रियं चन्द्रां ब्रभासां यशसाज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णेतपसोऽधिजातो वनस्पतिस्थवृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तुमायान्तरायाश्च बाह्यालक्ष्मीः उपैतु मां देवसखकीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वार्निर्नुदमे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिनी ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम्

निचदेवी मातरगुमसी वास मेकुम आर्द्रा पुष्किणी पुष्टि सुवर्णालि सूर्याँ हिणमय लक्ष्मी जातवेद महा आर्द्रा यणी यीम बिंग